श्रीमान् केशवा पुरुषोत्तमः सर्वासिवाधारणभूतादिर्निधरव्ययः सम्भवो मामनो भरता प्रभरा प्रभुरीश्वरः स्वयंभो शम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता दातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभमुरप्रभो विश्वकर्मा मनुस्पृष्टास्तविष्टास्तवरोध्रुवः आग्राह्या शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रभूतिस्ककुप्ताना पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धनवी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतरात्मवान् सुरेशा शरणं शरमा विस्मरेता प्रजाभवः अहं संवत्सलो व्याना प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरिच्युतः शाकपिरमेयात्मा सर्वयोगविनिश्चिता वसुर्वसुमना सत्या समात्मा संमितः समा अमोघा पुण्डरीकाक्ष वृषकर्मा वृषाकृतिः रुद्रो बहुशिरः बभ्रुर्विश्वयोनिः शुचिस्रवः अमृता स्वसतस्थाणुरवरारोहो महात्तमः सर्वगः सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माक्षः कृताकृतः चतुरात्माश्चतुर्व्यवहा चतुर्द्रष्टाश्चतुर्भुजः राजिर्विष्णुर्भोजनं भोक्ता सह जिष्णो जगदादिजः गोपियोजेत विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांसुर्मोघा शुचिरुर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वेद्यः सदा योगी वीरः माधवो मधो अतीन्द्रयो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादुतिः देस्योपुः श्रीमान् आत्मानं महादृढ महेश्वासो महीवर्ता श्रीनिवासः सतां गतिः अनुरुद्धासुरानन्दो गोविन्दो गोपिदां पतिः मरीचिर्दमनो हंसा सुपर्णो भुजगोत्तमः हिरण्यनाभा सुतपाः पद्मनाभः प्रजापति अमृत्यो सर्वधृक्संगा सन्धाता सन्ति मानिस्थिरः अजो दुर्मषडास्तास्त्रा विष्णुतात्मा सुरारिः गुरोर्गुरुत्तमो धाम सत्यः सत्यः पराक्रमः निमशो निमसा सुग्रीवाचिस्पतिः रुदारथी अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनोन्वृत्तात्मा संवृतः संवर्धनः अहं संवत्सको वह्निर्हरिजोधरणीधरः